गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः तस्मै श्री गुरुवे नमः। मम नाम शिंदे अमोलः अस्ति। लातूरनगरे महाराष्ट्रराज्ये भारतदेशे शारदा संस्कृत क्लासेस् इति नाम्ना विशेषवर्गं चालयामि। प्रायः 18-19 वर्षाणि अतीतानि। सर्वेषां संस्कृत शिक्षकाणां कृते तथा च शिक्षिकाणां कृते अहं नम्रपूर्वक विनन्तिं करोमि। यूयं सर्वे विद्यालयमध्ये महाविद्यालयमध्ये सर्वेषां छात्राणां कृते अतीव सुन्दररीत्या संस्कृतभाषाम् अध्यापयन्ति इति मनसा आनन्दं प्रचलति एव। तर्हि ये छात्राः संस्कृतभाषायाः सखोलतया व्याकरणदृष्ट्या अपि मार्गदर्शनं स्वीकर्तुम् इच्छन्ति तेषां कृते शारदा संस्कृत क्लासेस् मध्ये सर्वेषां छात्राणां यथा योग्य यथा समये अतीव सरलतया संस्कृतभाषायाः मार्गदर्शनं प्रचलति एव। संस्कृतभाषायां सम्भाषणं कथं करणीयं, सर्वेषां प्रश्नानाम् उत्तराणि कथं लेखनं करणीयम् एतस्य सम्यक्तया मार्गदर्शनमपि प्रचलति। तथा च अधुनापर्यन्तं बहवः छात्राः संस्कृतभाषायां 100% गुणाः स्वीकृतवन्तः तथा च स्वीकृतवत्यः अपि। ये छात्राः मम समीपे आगच्छन्ति ते स्वविद्यालयमध्ये स्वकक्षायाम् अपि क्रमाङ्कः प्रथमः स्वीकृत्य स्वस्य मातुः पितुः तथा च विद्यालयस्य शिक्षकाणाम् अपि उन्नतिं कुर्वन्ति एव। अहं मनसा पुनश्च एकवारं सर्वेषाम् अध्यापकानां कृते विनन्तिं करोमि, यदि भवतः परिचयात् मम समीपे ऑफलाइन तथा च ऑनलाइन माध्यमेन के अपि छात्राः आगच्छन्ति तर्हि अहं युष्माकं सर्वेषां संस्कृतशिक्षकाणां मनसा आभारमपि व्यक्तं कर्तुम् इच्छामि तथा च करोमि अपि। सहकार्यम् अपेक्षे। किमर्थं? कारणं वर्तते, संस्कृतभाषा तु सर्वासां भाषाणां जननी वर्तते। तथा च सर्वे छात्राः संस्कृतभाषायां सहजतया सरलतया 100% गुणाः स्वीकरणीयम् आवश्यकम् इति मम चिन्तनं प्रचलति। तथा च ये छात्राः लेखनकार्यमध्ये प्रमादाः कुर्वन्ति तेषां कृते अपि मार्गदर्शनं सम्यक्तया भवति एव। बहवः विद्यालयमध्ये एताः परीक्षाः भवन्ति तथा च अभवन् तेषां प्रश्नपत्रिका मम समीपे वर्तते। छात्राणां कृते तेषामपि सम्यक्तया मार्गदर्शनं भवति एव। अतः विनन्तिं करोमि। तथा च ये कोऽपि संस्कृतरसिकाः वर्तन्ते तथा च संस्कृतभाषायाः सखोलतया मार्गदर्शनं स्वीकर्तुम् इच्छन्ति तथा च संस्कृतभाषायाः किमपि शब्दस्य अर्थः काचित् समस्या अपि वर्तन्ते, प्रश्नाः अपि वर्तन्ते तर्हि मम कृते यूयं दूरध्वनिं कृत्वा प्रष्टुं शक्नुवन्ति। अहं मम ज्ञानमाध्यमेन अनुभवमाध्यमेन अतीव सरलतया तासां समस्यानां निर्मूलनं कर्तुं प्रयत्नं मनसा करोमि इति मम विश्वासः वर्तते। तथा च